విఘ్నాగహే శ్యామా పరిపాదయా. అందరు మంగళాన్ని ముట్టించుకున్నారు. మాదత్తే శివరాజా గజానన భగవానకి శోభాయేదస్య రాజ్యమాదత్తే శివరాజా సామ్రాజ్యో భాసోమేన యజతే దేవసువావేదాని అవేగం శుభవంతే ఏతావంతో వై దేవానాగం సవాః తయేవాస్మై సవాన్ ప్రయచ్చంతే తయేనం పునః రాజా భవతే గజానన భగవానకి ఏతస్య రాజ్యమాదత్తే यो राजा सम्राज्यो वा सोमेन यजते देवसुवामेतानि अवेगं शुभवन्ते एतावन्तो वै देवानागं सुवाः त एवास्मै सवान् प्रयच्छन्ते तयेनं पुनस्तुवन्ते राजाय देवसु राजा भवति सोमो वा एतस्य साङ्ग्रहण्यस्यायते इमां जनतागं सङ्गृह्णानीति द्वादशारत्नैरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौनी भवति पूर्वे मुञ्जाः पूज्यमेवावरुन्धे चित्ता नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेध समृद्धे सोमो वा एतस्य राज्यमादत्ते यो राजा सम्राज्यो वा सोमेन यजते देवसुवामेतानि अवेगं शुभवन्ते एतावन्तो वै देवानागं सवाः त एवास्मै सवान् प्रयच्छन्ते तयेनं पुनः सुवन्ते राज्याय देवसु राजा भवति त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षीयमामृतादिदिवा वै तदाह उत्किरन्ते भगस्य लेप्सन्ते मूते कृत्वा सजन्ते यथा जनं यदेव संकरोति तादृगेव तत् एष ते रुद्रवागित्याः अपवेक्षपर्यन्ते वर्षवर्षवरेक्ता वरसिद्धिविनायकस्वामिने नमः सम्राजं च विराजं च विश्रे आसत्तेन दशावत्तमानो निवेशन्नमृतमत्तं च हिरण्येन सवितारुधेन देवो याधुना विपश्यन् अग्निन्दोतं वृणीमहे अवतारं विश्ववेदसौ अस्य यज्ञस्य सुकृतो वर्षवर्षपरेक्ता श्रीवरसिद्धिविनायकाय नमः सूर्यहारतिं समर्पयामि सूर्य भगवान की जय गजानन भगवान की जय नमो बिल्विने च कवचने च नमः सुदाय च सुदसेनाय च वर्षवर्षपरेक्ता वरसिद्धिविनायकाय नमः इति बिल्वहारतिं समर्पयामि शुद्धोदकेन स्नापयामि गजानन भगवान की जय सद्याजातं प्रपद्यामि सद्याजाताय वै नमो नमः भवे भवेनाधि भवेव सुमान् भवोद्भवाय नमः आग्रहण्यस्यायते इमां जनतागं सङ्गृह्णानीति द्वादशारत्नीरशना भवति द्वादशमास ओम आशा आसेयम हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् वर्षे वर्षे वरेक्ता वरसिद्धिविनायकाय नमः हंसहारतिं समर्पयामि गजानन भगवान की जय नमो बिल्विने नमो वृद्धाय समृद्धने च नमो अग्र्याय च प्रथमाय च नमो आशिवे च जिराय च नमः शीघ्रियाय च शीभ्याय च वर्षे वर्षे वरेक्ता वरसिद्धिविनायकाय नमः इति गजहारतिं समर्पयामि घोरेभ्यः घोरेभ्यः घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यः नमस्तेऽस्तु रुद्रेभ्यः आशासेयं यमानोऽसौ आयुराशास्ते सुप्रजास्वमाशास्ते तया सुप्रविद्या माशास्ते पूजाहिष्करण माशास्ते गजानन भगवान की सुप्रजास्वमाशास्ते तया आशा आसेयं यमानोऽसौ आयुराशास्ते सुप्रजास्व
सजातवनस्यामाशास्ते उत्तरां देवयज्ञामाशास्ते भूयाः विष्करणमाशास्ते उत्तरां देवयज्ञामाशास्ते भूयाः विष्करणमाशा गजानन की विनायक मूर्ति की जगदम्बा विश्वकालिनी माता की हर नमः पार्वतीपते हर हर महादेव हर నిదానంగా